गणाधिपति नीलकण्ठ सीतापति सीतापति नामकर्ण बाणेश्वर लिंगेश्वर भुवनेश्वर ओम नमः शिवादि काशी विश्वेश्वर सत्यम शिवम सुंदरम ओम नमः ओम चुम सा गिरिजापते महामृत्युंजय शिवाय स्वाहा ओम उत्साह भवस्सा देवी ओम ह्रीं अमृताय स्वाहा ओम ह्रीं बले बले महाबले असाध्य साधिन्ये देवी ओम ह्रीं अमृताय स्वाहा ओम ह्रीं बले बले महाबले असाध्य साधिन्ये देवी ओम ह्रीं अमृताय स्वाहा ओम बले बले महाबले असाध्य साधिन्ये देवी ओम ह्रीं अमृताय स्वाहा ओम हुस्साहा ओम भवस्साहा ओम सस्साहा ओम भवस्सा दुर्गे लक्ष्मी स्वाहा ओम ह्रीं नमः दुर्गे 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 दुर्गे लक्ष्मी स्वाहा ओम हुस्साहा ओम भवस्साहा ओम सस्साहा ओम भवस्सा स्वाहा ओम ओम सर्वमंगले मंगले शिवे सर्वार्थ साधिके शरण्ये ब्रह्मभूमि नारायणी नमस्ते ओम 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 सर्वार्थ तीर्थम पुरेतानंद सर्वशक्ति हरे देवी नारायणी नमस्ते जगतेर जीवेर भक्तेर मनाঞ্চা পূর্ণার্থে উপস্থিত অনুভূত ভক্তবৃন্দ মঙ্গলার্থে দুর্গা দেবী চরণে নমো নমঃ। ओम क्रीं महाकाल भैरव सहित श्री श्री रामकृष्ण भवतारिणी फलहरिणी कालिका मातामयी स्वाहा। ओम क्रीं महाकाल भैरव सहित श्री श्री रामकृष्ण भवतारिणी फलहरिणी कालिका मातामयी स्वाहा। ओम क्रीं महाकाल भैरव सहित श्री श्री रामकृष्ण भवतारिणी फलहरिणी कालिका मातामयी स्वाहा। ओम क्रीं महाकाल भैरव सहित श्री श्री रामकृष्ण भवतारिणी फलहरिणी कालिका मातामयी स्वाहा। ओम क्रीं महाकाल भैरव सहित श्री श्री रामकृष्ण भवतारिणी फलहरिणी कालिका मातामयी स्वाहा। ओम।